विभावना विनापि स्यात् कारणं कार्यजन्म चेत् कार्याजनिर्विशेषोक्तिः सति पुष्कलकारणे इति द्वयोरपि अपि अलङ्कारयोः इदं पृथक् पृथक् लक्षणम्। परस्परं प्रतीपौ इमौ अलङ्कारौ विरुद्धौ अलङ्कारौ। कारणं विना अपि कार्यजन्म चेत् विभावना इति अलङ्कारः। कारणं विना एव कार्यस्य वर्णनं क्रियते चेत् तत्र विभावना इति अलङ्कारः भवति। एतमलङ्कारं विरुध्य परिभावितः अन्यः अलङ्कारः विशेषोक्तिः पुष्कलकारणे सति। पुष्कलं कारणं नाम समर्थं दृढं दृढं समर्थं कारणं पुष्कलकारणम्। पुष्कलकारणे सति समर्थकारणे सति कार्य अजनिः कार्यस्य अनुत्पत्ति। समर्थकारणमस्ति किन्तु कार्यं न जायते इति वर्णनं विशेषोक्त्यलङ्कारः। कार्यं जायते इति वर्ण्यते किन्तु कारणं नास्ति। जगति यत् सम्भवति सर्वमपि कार्यकारणसम्बन्धेनैव खलु सम्भवति। कार्यकारणभावसम्बन्धं विना किमपि न घटते जगति। कविवर्णनाप्रपञ्चे इत्थमपि सम्भवति। कारणं विना अपि कार्यजन्म चेत् विभावना अलङ्कारः। पुष्कलं कारणम् अस्ति चेदपि कार्यस्य अजनिः नाम अजन्म अनुत्पत्तिः। जनिः नाम जन्म उत्पत्तिः, अजनिः अजन्म अनुत्पत्तिः। विशेषोक्त्यलङ्कारः। परस्परौ प्रतीपौ विरुद्धौ खलु अलङ्कारौ विरुद्धौ अलङ्कारौ। कारणं विना कार्यस्य वर्णनं, कारणं विना कार्यं जायते इति वर्णनीयमस्ति। कारणम् अस्ति चेदपि कार्यं न जायते इति वर्णनं उल्टा। कार्याजनिर्विशेषोक्तिः सति पुष्कलकारणे। अत्र तथा अस्ति। किमस्ति अत्र? यः कौमारहरः स एव हि वरः ता एव चैत्रक्षपाः। सर्वमपि प्राक्तनमेव अस्ति। तेजोन्मीलितमालते सुरभयः प्रौढाः कदम्बानिलाः सा चैवास्मि। तथापि तत्र सुरतौ व्यापार लीलाविधौ रेवा रोधसि वेतसि तरुतले चेतः समुत्कण्ठते। सर्वं प्राक्तनमेव अस्ति चेदपि उत्कण्ठा न भवेत्। उत्कण्ठायाः कारणसामग्री अत्र नास्ति। विरह शोककारणस्य अत्र कारणं नास्ति। स एव भर्ता अस्ति, सापि सा एव अस्ति। वायवः अपि ते एव सन्ति, रात्रयः अपि ताः एव। विरुद्धः पीडायाः अत्र कारणं नास्ति चेदपि उत्कण्ठते इति वर्णनं कृतम्। अर्थात विनापि कारणं कार्यजन्म। किं कार्यमत्र? उत्कण्ठा कार्यम्। उत्कण्ठा नाम उत्सुकत्वम्। उत्कण्ठा अत्र कार्यम्।
उत्कण्ठायाः कारणं किमपि अस्ति वा श्लोके? किमपि कारणं नास्ति। भर्ता कुत्रचित् दूरे अस्ति चेत् भर्ता तां न पश्यति, न भाषते चेत् एवं भिन्नं कारणं वक्तव्यम्। उत्कण्ठायाः उत्पत्तौ कारणं नास्ति, अथापि चेतस्समुत्कण्ठते। स्पष्टं तथापि इति कथयति। कारणं नास्ति। विभावनालङ्कारः इति दृश्यते। इदानीम् अपरं पार्श्वं परिशीलयामः श्लोकस्य। तेन किं भवति पश्यामः। विशेषोक्त्यलङ्कारः द्रष्टव्यः खलु। अलङ्कारस्य लक्षणं किम् अस्ति? कार्य अजनिः। कार्य अजनिः। यः कौमारहरः स एव हि वरः ता एव चैत्रक्षपाः तेजोन्मीलितमालती सुरभयः प्रौढाः कदम्बानिलाः सा चैवास्मि तथापि तत्र सुरतौ व्यापारलीला विधौ रेवारोदसी वेतसी तरुतले चेतस्समुत्कण्ठते। अत्र तस्याः किमुच्यते? उत्कण्ठायाः अभावः। इदानीं स एव भर्ता, भर्तापि स एव, पार्श्वसामग्र्यः अपि ताः एव सन्ति। तस्मात् कारणात् किं भवेत्? उत्कण्ठायाः अभावः भवेत् खलु। तस्य फलितांशः तथैव स्यात् खलु। उत्कण्ठायाः अभावः। तो हि भर्ता अस्ति, रात्रयः सन्ति, तायो वायवः सर्वं तथैव अस्ति। उत्कण्ठायाः अभावः भवेत्। अभावः न जातः। कार्य अजनिः। कदा? पुष्कले कारणे सति। उत्कण्ठानुत्पत्तौ पुष्कलं कारणमस्ति, अथापि उत्कण्ठानुत्पत्तिः न जाता। उत्कण्ठा उत्पत्तिरेव जाता खलु, अनुत्पत्तिः न जाता, कार्यं न उत्पन्नं। उत्कण्ठा अनुत्पत्तिरूपं कार्यं न जातं। कारणमासीत् वा? कारणमासीत्। स एव भर्ता, भर्ता न मृतः, नापि वियुक्तः। स्पष्टमस्ति खलु। अपरपार्श्वं चिन्तयामश्चेत् अयमलङ्कारः भवति। उत्कण्ठा अत्र कार्यम्। अत्र अनुत्कण्ठायाः उत्पत्तिः कार्यम्। पद्यस्य चिन्तनम् अन्यथा क्रियते। स एव भर्ता अस्ति, यः कौमारः हरः स एव वरः ता एव चैत्रक्षपाः। सुन्दररात्रयः अपि ताः एव सन्ति, तत्रापि न्यूनता नास्ति। पुनः फ्यान् व्यवस्था नासीत् तदा, एसी इत्यादिकं। कदम्बवायुः, कदम्बवायुः अपि स एव अस्ति, सोपि किमुच्यते? फ्रेग्रेंट,
गन्धभरितः तादृशः वायुः अस्ति। नर्मदायाः तदेव तीरमस्ति। प्रदेशः सम्यक् नास्ति इत्यपि वक्तुं न शक्यं, गार्डन् सम्यक् नास्ति इति वक्तुमपि न शक्यं। सर्वसामग्र्यः ताः एव सन्ति। तस्मात् कारणात् विरहपीडा न भवेत् खलु। अभावे सति भवति विरहपीडा। भर्ता नास्ति, विरहपीडा भवति। विरहपीडा न भवेत्। विरहपीडा जाता। उत्कण्ठते इत्यस्ति खलु वर्णनं। चेतः उत्कण्ठते, चेतः उत्सुकत्वं प्राप्नोति, विरहपीडां प्राप्नोति। विरहः न भवेत्, विरहः जातः। विरहस्य कारणं नास्ति। भर्तृभावः अस्ति चेत् विरहस्य कारणमस्ति इति वक्तुं शक्यं। भर्ता तु तिष्ठति। तर्हि कारणं विनापि कार्यमुत्पन्नम्, उत्कण्ठारूपकार्यमुत्पन्नम्। फस्ट् स्टेप्। कयाचित् दृष्ट्या इत्थं चिन्तनम्। अपरा दृष्टिः अस्ति, भर्तापि स एव, पार्श्वसामग्र्यः अपि ताः एव सन्ति। तस्मात् अनुत्कण्ठायाः उत्पत्तिः भवेत्। विरहपीडा अभावरूपकार्यं भवेत्। विरहपीडा अभावरूपं कार्यं भवेत्। अभावरूपं कार्यम् उत्पन्नं वा न उत्पन्नं। तर्हि कार्य अजनिः, कार्यस्य अनुत्पत्तिः सति पुष्कलकारणे। पुष्कलं कारणमस्ति, अनुत्पत्तौ कारणमस्ति। भर्त्रादयः सन्ति खलु। अनुत्पत्तिरूपं कार्यं भवेत्। तर्हि तत् कार्यं न जातं। कार्य अजनिः, कार्य अनुत्पत्ति सति पुष्कलकारणे। कः अलङ्कारः भवद्भिः चिन्त्यते? अस्मिन् श्लोके कः अलङ्कारः इति निर्णयः? बहु स्पष्टमस्ति खलु। बहु स्पष्टमस्ति। काव्यप्रकाशकारः उक्तवन्तः एकोऽपि अलङ्कारः न स्फुटः। एकोऽपि अलङ्कारः न स्फुटः तर्हि अकाव्यं, तथा न मन्तव्यम्। अस्फुटः अलङ्कारः चेत् तत् काव्यमिति स्वीकरणीयम् इति काव्यलक्षणप्रसङ्गे उक्तवान्। यतोहि एकस्य निर्णयः क्रियते इति, तथा एव निर्णयः किमर्थं क्रियते इति प्रश्नः भवति। एवमपि निर्णयः क्रियते। सन्देहः भवति। सन्देहसङ्करः उमामुखे बिम्बफलादरोष्ठे व्यापारयामास विलोचनानि इति शिवस्य वर्णने उच्यते। उमा यदा शिवस्य पार्श्वमागतवती तदा एव कामः किं कृतवान्? शिवे बाणप्रयोगं कृतवान्। तदा शिवः तपश्चरणात् बहिर्मुखः जातः। उमा पुरस्तात् दृष्टा पार्वती। तदा तस्याः बिम्बफलसमाने ओष्ठे त्रीणि लोचनानि प्रसारयामास, व्यापारयामास विलोचनानि। उमामुखे बिम्बफलादरोष्ठे, बिम्बफलादर समान ओष्ठयुक्ते उमायाः मुखे त्रीणि लोचनानि प्रसारयामास। अर्थात् सम्यक् तस्याः मुखं सः परिशीलितवान्, अवलोकितवान् इत्यर्थः। अत्र
चुम्बनेच्छया व्यापारयामास। चुम्बनेच्छया लोचन व्यापारः कृतः इति अर्थो वा व्यङ्ग्यार्थो वा लोचन व्यापारः कृतः अस्ति इति कारणात् चुम्बनेच्छा ध्वन्यते वा इति प्रश्नः सन्देहः। चुम्बनार्थम् एवं व्यापारं कृतवान् इति अर्थः ध्वन्यते वा, अथवा एवं मुखे लोचन व्यापारः कृतः अस्ति इति कारणात् चुम्बनेच्छा ध्वन्यते वा इति प्रश्नः। तद्वदत्रापि सन्देहः। तस्मात् अस्माकं यथा संख्याः सन्ति खलु, संख्याः प्रथम एकम् इति 9 पर्यन्तं खलु संख्या। ततः परं मिक्सिङ्ग् भवति। यदा मिक्सिङ्ग् भवति तदा भिन्ना संख्या इति गण्यते, भिन्ना एव संख्या। तद्वत् अलङ्काराः पृथक् पृथक् बहवः सन्ति। उत्प्रेक्षा, रूपकम् इत्यादि पृथक् पृथक् अलङ्काराः सन्ति। अलङ्काराणां मिश्रणं यदा भवति तदा भिन्नः अलङ्कारः इति गणना। तस्य सङ्करालङ्कारः नाम सङ्करः संसृष्टिः इति तत्रापि भेदः अस्ति। तिलतण्डुलन्यायेन संयोगः अस्ति चेत् संसृष्टिः, नीरक्षीरन्यायेन संयोगः अस्ति चेत् संकरः। अलङ्कारद्वयस्य अथवा त्रयस्य वा चतुष्टयस्य वा मिश्रणं यदा भवति तदा मिश्रणं तत् भिन्नः अलङ्कारः। यथा 1, 1, 2, 3 भिन्नाः संख्याः सन्ति। इदानीम् येषां मिश्रणं यदा कुर्मः 12 इति जातं। 1, 2 1, 2 इति न उच्यते, 12 इत्युच्यते। मिश्रणं भिन्नमेव इत्यर्थः। तद्वत् द्वयोः पृथक् पृथक् अलङ्कारयोः संयोगः पृथगेव कश्चन अलङ्कारः। द्वयोरलङ्कारयोः संयोगः श्लोके अस्ति। संयोगः द्विधा भवितुमर्हति। संसृष्टिः संकरः इति द्वाभ्यां नामभ्याम् उच्यते। संसृष्टिः नाम केवलं सम्बन्धः, संयोग, सम्पर्कः। तिलतण्डुलन्यायेन संयोगः संसृष्टिः इत्युच्यते। तिलतण्डुलन्यायेन अर्थात् तत् पृथक्करणं शक्यते। तिलतण्डुलयोः मिश्रणमस्ति चेत् कथञ्चित् पृथक्करणं शक्यते खलु, पृथक्करणं शक्यते। तदेव जलेन साकं क्षीरं वयं संयोजयामश्चेत् इदानीं पृथक्करणं न शक्यं, नैव भवति। तस्मात् नीरक्षीरन्यायेन संयोगः संकरः इति। संकर जायते वर्णसंकरः इत्यादि तथैव। एषः किं वर्णीयः इति न ज्ञायते। जायते वर्णसंकरः। यत्र द्वयोः अंशयोः मिश्रणं पृथक् पृथक् द्रष्टुं न शक्यं तत्र संकरः इति शब्दप्रयोगः भवति। संकरेपि समप्राधान्यसंकरः, एकवाचकानुप्रवेशसंकरः, सन्देहसंकरः त्रिधा अस्ति। तद्मास्तु अत्र सन्देहसंकरः
कः अलङ्कारः इति नास्ति, द्वयोः अलङ्कारयोरपि स्फुरणं भवति। तस्मात् सन्देहसङ्करः इति पृथक् कश्चन अलङ्कारः सः स्पष्टः। सन्देहः सम्भवति इति सन्देहस्य स्पष्टता अस्ति खलु। सन्देहसङ्कराद्यलङ्कारान् काव्यप्रकाशकारोऽपि प्रतिपादितवान्, किन्तु अत्र नाङ्गीकरोति। कोऽपि अलङ्कारः नास्ति इत्युक्तवान्, स्फुटतया कोऽपि नास्ति। अरे सन्देहसङ्करस्य स्फुटत्वं, द्वयोऽप्यलङ्कारौ सन्दिग्धौ, तर्हि सन्देहसङ्करः शास्त्रे वर्णितः अस्ति अयं भेदः। तदेव उक्तवान् एतच्चिन्त्यं। तस्मात् भवतां यः आचार्यः अस्ति सः दृष्टान्तश्लोकमपि सम्यक् व्याख्यातुं न पारयति। श्लोकः एषः श्लोकः कीदृशम् अर्थं दर्शयति, ध्वनयति, प्रतिपादयति इति न ज्ञायते। पुरुषसरस्वती इति ख्यातिं प्राप्तवान्, प्रायः शिष्याः एव ख्यातिं कृतवन्तः। उदाहरणश्लोकः सम्यक् देयः खलु। कोऽपि अलङ्कारः स्फुटतया नास्ति। उदाहरणश्लोकः अपि युष्मत् गुरुणा सम्यक् न प्रदत्तः। पूर्वपक्षिणः जनान् आक्षिप्तवान् दर्पणकारः। उदाहरणश्लोकप्रदाने अपि भवतां गुरुः अशक्तः अस्ति। उदाहरणमेवं न भवति एतत्। अस्फुटालङ्कारत्वे यत् उदाहृतमस्ति तच्चिन्त्यं। यतोहि अस्फुटालङ्कारोदाहरणम् इदं न भवति सन्देहसङ्करालङ्कारस्य स्फुटत्वात्। कयोः सन्देहः? विभावनालङ्कारः विशेषोक्त्यलङ्कारः इत्यनयोः संदिग्धसङ्करः जातः। स तु स्फुटः। तस्य पृथगलङ्कारत्वं शास्त्रकारैः स्वीकृतमेव अस्ति। स्वयं काव्यप्रकाशकारो अङ्गीकरोति, शङ्कराद्यलङ्कारं सः स्वीकरोति। पश्यतु, उदाहरणश्लोकमपि दातुम् असमर्थः भवतां गुरुः कीदृशः स्यात्? केचन तथा भवन्ति, वस्त्रं धृत्वा आगच्छति, वैट् ड्रेस् भवति, एवं तिलकादिकं भवति, अन्तः किमपि न भवति। हंसमध्ये भको यथा इति वाक्यमस्ति। हंसानां मध्ये केचन बगकपक्षिणात् मध्ये स्थिता, सर्वे दृष्टवान्, ओ हंसा बहु रमणीया इति उक्तः। सर्वे हंसा न सन्ति, बकाः मध्ये प्रविष्टाः। तथा स्यादेव। गुरुकुलं भवतां सम्यक् नास्ति। अस्मद्गुरुकुलं कलिङ्गदेशमागत्य प्रविशन्ति अध्ययनार्थं, विद्यासङ्ग्रहं कुर्वन्ति। ईदृशं दुर्बलं ग्रन्थं दृष्ट्वा भवन्तः अन्यथा मार्गमेव अनुसरन्ति। उदाहरणश्लोकः अपि असमीचीनः। अस्फुटालङ्कारत्वे यत् उदाहृतमस्ति तत् असत्। सन्देहसङ्करालङ्कारस्य स्फुटत्वात्। पश्यतु, काव्यप्रकाशकारस्य स्थितिः। काव्यप्रकाशकारं केचन पृष्टवन्तः, तव खण्डनमित्थं कृतवान्। रे युवकः अस्ति, सः न परिशीलितवान् ग्रन्थं सम्यक्, न किमपि वदति। भवतु भवतु। वृद्धः काव्यप्रकाशकारः, ओ विश्वनाथो वा, सः युवकः अस्ति, अध्ययनं पर्याप्तं नास्ति, भवतु भवतु इति उक्तवान्। मया उक्तं किमिति मया ज्ञायते, एवमुक्तं। वृद्धाः इत्थं कथयति। दोषं कृत्वा पुनः समर्थयन्।
एतेन किं जातम् अदोषं गुणवत् काव्यम् अलङ्कारैरलङ्कृतं रसान्वितं कविः कुर्वन् कीर्तिं प्रीतिं च विन्दति इत्यादीनापि काव्यलक्षणत्वम् अपास्थितम्। भोजराजः अलङ्कारशास्त्रे अपि प्रसिद्धः, ज्योतिषे, शिल्पशास्त्रे, बहुत्र प्रसिद्धः, सङ्गीते भोजराजः। व्याकरणेपि ग्रन्थं कृतवान्, बहुशास्त्रपण्डितः। सः अलङ्कारशास्त्रग्रन्थद्वयं कृतवान्, शृङ्गारप्रकाशः, सरस्वतीकण्ठाभरणं, द्वयोपि महान्तौ ग्रन्थौ। चतुर्गुणितग्रन्थः अस्मात् चतुर्गुणितग्रन्थः भवितुमर्हति, शृङ्गारप्रकाशः भोजराजस्य। सः स्वग्रन्थे उक्तवान् काव्यलक्षणं किम् इति चेत् एवम् उक्तवान्, अदोषं गुणवत् दोषरहितं गुणवत् गुणयुक्तं अलङ्कारैरलङ्कृतं, यत्किञ्चित् अलङ्कारयुक्तम् इत्यर्थः, रसान्वितं रसयुक्तं काव्यं तत् कुर्वन् कविः कीर्तिं प्रीतिं च विन्दति। कीर्तिं पुनः प्रीतिं नाम सन्तोषम् आनन्दं विन्दति लभते इति उक्तवान्। भोजराजदृष्ट्या एतत् काव्यं दोषरहितं गुणयुक्तं अलङ्कारयुक्तं रसयुक्तं तत् काव्यम्। इदानीं काव्यप्रकाशकारकृतलक्षणस्य खण्डनेन तादृशं सर्वं यत्किञ्चित् लक्षणं तत् खण्डितं भवति। यतोहि दोषरहितौ इति वक्तुं न शक्यं, प्रदर्शितवान् पूर्वं। गुणयुक्तौ इत्यपि वक्तुं न शक्यं, तदपि प्रदर्शितवान्। सालङ्कारौ इत्यपि वक्तुं न शक्यं, तदपि प्रदर्शितवान्। तर्हि किमुक्तं लक्षणं? सर्वैः प्रायः तथैव उक्तम्। अत एव उक्तवान् इत्यादीनाम् अपि, इत्यादिशब्देन बहवः उक्ताः। हेमचन्द्रः कुन्तकः गृहीतः, बहवः तादृशाः तत्तत्कालीनाः खण्डिताः। केवलं काव्यप्रकाशकारस्य लक्षणं सुष्ठु खण्डितवान्, तेन काव्यप्रकाशकारवत् लक्षणम् अन्ये ये उक्तवन्तः तेषां सर्वेषां लक्षणानि खण्डितानि जातानि। कथम? एक मार बहुत टुकड़ा, दो टुकड़ा नहीं है, बहुत टुकड़ा हो गया। काव्य लक्षणत्वम् अपि परास्तम् अपास्तम् नाम तत् खण्डितं निरस्तम्। आनन्दवर्धनाचार्यः बहुश्रेष्ठः इति उच्यते, तस्य लक्षणं बहु सम्यक् न, तेनापि लक्षणं समीचीनं न उक्तं। यत्तु ध्वनिकारेणोक्तं काव्यस्यात्मा ध्वनिः इति। ध्वनिकारः आनन्दवर्धनाचार्यः, ध्वनिकारेण यदुक्तं काव्यस्यात्मा ध्वनिः, काव्यस्य आत्मा प्रधानभूतः अंशः भवति ध्वनिः इति उक्तवान्। आनन्दवर्धनग्रन्थस्य प्रथमकारिका एवमेव आरभ्यते। काव्यस्यात्मा ध्वनिरिति बुधैर्यः समाम्नात पूर्वः तस्याभावं जगदुरपरे भाक्तमाहुस्तमन्ये। एवमेव आरम्भः अस्ति ग्रन्थस्य। तस्मात् काव्यस्यात्मा ध्वनिः इति शब्दप्रयोगः ग्रन्थे अस्ति, प्रथमतया एव अस्ति। तत्र तत्किं वस्त्वलङ्कार रसादिलक्षणस्त्रिविध त्रिरूपोध्वनिः काव्यस्य आत्मा उत रसादिमात्रो वा न आद्यः प्रहेलिकादौ अतिव्याप्तेः द्वितीयश्चेत् ओमिति ब्रूमः।
अलङ्कारशास्त्रे आनन्दवर्धनेन एव काचित् व्यवस्था कृता। ध्वनिः काव्यात्मा, ध्वनिः त्रिविधः अस्ति। वस्तुध्वनिः, अलङ्कारध्वनिः, रसध्वनिः। गतवर्षे अस्माभिः दृष्टमासीत्। दर्पणकारः इदानीं ध्वनिकारस्य शिष्यान् पृच्छन्नस्ति, भवतां गुरुः यदुक्तवान् काव्यस्यात्मा ध्वनिः इति, अस्य वाक्यस्य आशयः यदि इत्थं स्यात्, त्रिरूपः ध्वनिः काव्यस्य आत्मा, वस्तुध्वनिर्वा भवतु, अलङ्कारध्वनिर्वा भवतु, रसध्वनिर्वा भवतु, सः काव्यस्य आत्मा इति आशयः अस्ति वा, अथवा केवलं रसध्वनिः काव्यस्य आत्मा, एवम् आशयः अस्ति वा? आशयः कः? भवतां गुरूणाम् आशयः कः अस्ति अत्र? आनन्दवर्धनस्तु न लभ्यते, मृतः। अनुयायिनः शिष्याः लभ्यन्ते। तदेव पृष्टवान्, तत् किं वस्त्वलङ्कार रसादिलक्षणः त्रिरूपोध्वनिः, वस्तुध्वनिः, अलङ्कारध्वनिः, रसध्वनिः इति त्रिरूपः ध्वनिः काव्यस्य आत्मा वा उत अथवा रसादिमात्रो वा ध्वनिः काव्यस्य आत्मा, केवलं रसध्वनिः काव्यस्य आत्मा इत्यस्ति वा? अतो हि ध्वन्यालोकग्रन्थे तथा काचित् कारिका काव्यस्य आत्मा स एव अर्थः तथा चादिकवेः पुरा क्रौञ्चद्वन्द्ववियोगोत्थः शोकः श्लोकत्वमागतः इति रसध्वनिरेव वस्तुतः काव्यस्य आत्मा इति सः उक्तवान्। मूलतः स्वग्रन्थे उक्तवान्, काव्यस्य आत्मा नाम रसध्वनिरेव। लोचनकारः तत् विस्तरेण व्याख्यातवान्। वस्तुतः काव्यस्य आत्मा कः? रसध्वनि, नो डौट्। आनन्दवर्धनाचार्यस्य सिद्धान्तः तथा अस्ति। रसादृते न कश्चिदर्थः प्रवर्तते इति भरतमुनि नाट्यशास्त्रे। रसं विना काव्यमेव न प्रवर्तते। काव्यसृष्टेः पूर्वं कवेः का स्थितिः भवति? रसानुभवस्थितिः उत्पद्यते। मूढेव भिन्नं भवति। यदा मूढ अंतर्मुखं भवति तदा काव्यम् उत्पद्यते। काव्योत्पत्तेः पूर्वं तत्तदानन्दमनुभवति कविः। स्वानन्दः अन्तः यः प्राप्तः अस्ति तमनुभवमेव वाचा यदा प्रकाशयति तदा काव्यं भवति। इदानीं तादृशेन काव्येन तादृशमनुभवं प्राप्तुमर्हति सहृदयः। तस्मात् काव्योत्पत्तेः पूर्वं यः आत्मानन्दानुभवः अन्तः उत्पन्नः स एव अनुभवः तस्मिन् काव्ये तिष्ठति। तस्मात् तत् काव्यं ज्ञात्वा अन्यः तादृशमनुभवं स्वस्मिन् प्राप्तुमर्हति। रसः एव काव्यप्रवृत्तेः मूलम्। सहृदयः काव्यं श्रुत्वा आनन्दं प्राप्नोति, कविः काव्यकरणात् पूर्वम् आनन्दं प्राप्नोति इति भेदः। कवेः स्वानन्दानुभवार्थं काव्यरूपमाध्यमम् अनपेक्षितम्। सहृदयस्य तु काव्यरूपं माध्यमम् अपेक्षितमस्ति आनन्दार्थम्। रसः एव प्रधानः काव्यस्य आत्मा। तस्मात् पृच्छन्नस्ति उत रसादिमात्र रूपमात्र वा ध्वनिः काव्यस्य आत्मा इति प्रश्नः। न आद्यः
प्रथमः पक्षः स्वीकर्तुं न शक्यः। वस्तुध्वनिः नाम केवलं मैटर ध्वन्यते, विषयः ध्वन्यते। गतोस्तमर्कः इति वाक्यमस्ति। संध्यावन्दनं कुरु इति अर्थः लब्धः। वस्तुध्वनिः, विषयः द्योत्यते। वस्तुध्वन्यात्मक वस्तुवात्मक ध्वनिः अपि काव्यात्मा इति उच्यते चेत् प्रहेलिकादौ अतिव्याप्ते तथा वक्तुं न शक्यते। प्रहेलिका नाम ज्ञायते वा? यापि संस्कृते अन्यशब्दः न। प्रहेलिका नाम इत्थमुच्यते। पश्यन्तु, पादः नास्ति, करः अस्ति, वक्षः अस्ति, शिरो नास्ति, अथापि सर्वेषां देहान् आरोहति। अयं कः इति प्रश्नः। पादः नास्ति, करः अस्ति, वक्षः अस्ति, शिरः नास्ति। शर्ट किमुच्यते? तादा। प्रहेलिका, प्रहेलिकायां तथैव ध्वन्यते खलु, शर्ट इति अर्थः ध्वन्यते, व्यज्यते। गतोस्तमर्कः संध्यावन्दनं कुरु इति उक्तः। प्रहेलिकापि काव्यं स्यात्। वस्तुध्वनिरपि काव्यमित्यङ्गीक्रियते वा? प्रहेलिकापि काव्यं स्यात्। प्रहेलिका काव्यमिति पूर्विकापि न स्वीकृतवन्तः, सहृदयापि न स्वीकुर्वन्ति। प्रहेलिका न काव्यम्। वात्स्यायनोक्त चतुष्षष्टि कलासु काव्यकला भिन्नतया वर्णिता अस्ति। प्रहेलिका कथन कलापि भिन्नतया वर्णिता अस्ति। चतुष्षष्टि कलासु भिन्ना एव कला। प्राचीनकालात् तथैव प्रहेलिका न काव्यम्। यदि वस्तुध्वनिः अस्ति चेत् काव्यमिति अङ्गीक्रियते चेत् ध्वनिकारवत् प्रहेलिकापि काव्यम् इति आपत्तिः। तस्मात् वस्तुअलङ्काररूपं न वस्तुअलङ्कारध्वन्यात्मकं वाक्यं काव्यम् इति आशयः स्वीक्रियते चेत् तन्न भवति। प्रहेलिकादौ काव्यलक्षणम् अतिव्याप्नोति। अलक्ष्ये लक्षणस्य प्रसारः, गमनम् अतिव्याप्ति। लक्ष्यभिन्नस्थलेपि लक्षणं प्रवर्तते। द्वितीयश्चेत् ओमिति ब्रूमः। द्वितीयः पक्षः केवलं रसध्वनिः काव्यस्य आत्मा। तदा रसात्मकशब्दार्थौ काव्यम् इति जातम्। रसात्मकौ शब्दार्थौ काव्यमिति चेदङ्गीक्रियते। ओम् इति ब्रूमः। ओंकारः अङ्गीकारार्थे स्वीक्रियते। सभायां यत्किञ्चित् प्राप्तुं काचित् सभा मीटिङ्ग् क्रियते। सभायां मीटिङ्ग् भवति, चर्चा भवति। ततः परं केचन निर्णयाः स्वीक्रियन्ते। सभायां निर्णयाः लिख्यन्ते। ततः परं कश्चन तत् पठति। प्रतिवर्षमस्माभिः अस्मिन् दिने एतत् कर्तव्यम् इति निर्णयः स्वीकृतः, प्रथमः निर्णयः। तदा सर्वे ओम् इति कथयति। अङ्गीकारः अस्ति इत्यर्थः अस्माकम्। ओम् ओम् अङ्गीकारार्थे प्रयुज्यते। द्वितीयश्चेत् ओम् इति ब्रूमः। अङ्गीकारः अस्ति अस्माकम् इति वयं वदामः।
अयं काव्यात्मा रसवन्तौ शब्दार्थौ काव्यम् इति स्थितं काव्यलक्षणं तर्हि स्वीक्रियते। तदा ध्वनिकार शिष्याः पृष्टवन्तः किञ्चित् भवता किञ्चित् सिद्धान्तः सम्यक् न ज्ञायते, केवलं रसध्वन्यात्मकौ शब्दार्थमेव काव्यम् इति उच्यते चेत् वस्तुध्वन्यात्मकवाक्येषु काव्यत्वं न भवति खलु। वस्तुध्वन्यात्मकश्लोकाः अपि सन्ति काव्यश्लोकाः। सर्वे श्लोकाः रसध्वन्यात्मकाः न भवन्ति, वस्तुध्वन्यात्मकाः अपि भवन्ति। रसध्वन्यात्मकाः सर्वे श्लोकाः न भवन्ति, विरलाः भवन्ति। वस्तुध्वन्यात्मकाः श्लोकाः एव बहवः साहित्यप्रपञ्चे। तदा किं भवति, वस्तुध्वन्यात्मकः श्लोकः काव्यमेव न इति भवति। तथा भवति खलु। एतद्ध्वनिमात्रयुक्तौ शब्दार्थौ काव्यम् इति उच्यते चेत् एतद्ध्वनिमन्तौ शब्दार्थौ काव्यं न इति जातं। तदा किं जातं, वस्तुध्वन्यात्मकं काव्यमिति यत् स्वीकृतमस्ति तत् न काव्यमिति जातं तव लक्षणे। सत्यं तादृशश्लोकाः एव बहवः, वस्तुध्वन्यात्मकश्लोकाः एव बहवः भवन्ति। ननु यदि रसादिमात्रो ध्वनिः काव्यस्य आत्मा, रस भाव इत्यादि मात्रो ध्वनिः काव्यस्य आत्मा इति स्वीक्रियते, तदा आपत्तिः अस्ति। का अस्ति? श्लोकः प्रदत्तः अयं प्राकृतश्लोकः, अत्था एत्थ निमज्जयि एत्थ अहं असअं पलोयेहि। संस्कृतानुवाद अत्र ग्रन्थे नास्ति, भवतां ग्रन्थे स्यात् अत्ता अत्र निमज्जति, अत्ता एत्थ निमज्जयि, अत्ता अत्र निमज्जति, एत्थ अहं असअं पलोयेहि। अत्र अहं दिवसकं प्रलोकय, मा पहि रक्ति अंधिय, मा पहिह मा पथिक रात्र्यंधक। रात्र्यंधः इत्यस्ति वा रात्र्यंधकः इत्यस्ति? अंधक, रात्र्यंधक। सज्जाये मह निमज्जिहिसि, शय्यायां मह नाम मम अथवा मे अस्ति वा मम, सज्जायां मम निमज्जिहिसि निमज्जसि। शयिष्ठाः इति लिखितवान् खलु सः, किं लिखितवान्? निमङ्क्ष्यसि। भविष्यत् प्रयोगः नास्ति वस्तु, प्राकृते लट्लकारप्रयोगे एव कृतः, निमज्जयिसि निमङ्क्ष्यसि। अत्ता अत्र निमज्जति, अत्र अहं दिवसकं प्रलोकय, मा पथिक रात्र्यंधक, शय्यायां मम निमङ्क्ष्यसि। एवं कश्चन प्रसङ्गः अस्ति। पूर्वकाले प्रयाणं कर्तव्यमासीत्, प्रयाणं पद्भ्यां क्रियते स्म। केचन धनिकाः यानानि स्वीकुर्वन्ति स्म। यानान्यपि तत् अश्वैः उष्यमानं यानम् अथवा गोवृषभैः उष्यमानं यानम्। एवं यान्त्रिकं यानं तदा नासीत्।
रथः तेन गच्छन्ति स्म, दूरप्रयाणं तेनैव भवति स्म। किन्तु ये धनिकाः न भवन्ति तेषां तु पद्भ्यामेव चलनमासीत्, प्रयाणं क्रियते स्म। इतः आरभ्य झार्खण्ड् पर्यन्तं गन्तव्यमस्ति चेत् सप्ताहात्मककालः आवश्यकः इति स्वीकुर्मः। यान् वा भवतु सप्ताहात्मककालः आवश्यकः। प्रयाणमस्माभिः आरभ्यते। किञ्चित् प्रदेशः अस्माभिः गम्यते, सायङ्कालः भवति, रात्रिकालः प्रत्यासीदति, समीपः भवति, तदा कुत्रचित् वासः क्रियते। रात्रौ तत्र उषित्वा प्रातः पुनः प्रयाणारम्भः भविष्यति। प्रतिदिनम् इत्थमेव क्रियते। सायङ्गृहपद्धतिः इति उच्यते। नृपाः केचन इत्थं कुर्वन्ति स्म पूर्वकाले। प्रजानां तत्र समृद्धिः दारिद्र्यम् इत्यादिकं कीदृशमस्ति इति परीक्षितुम् एवं गच्छन्ति स्म। सायङ्गृहपद्धतिः इत्युच्यते। अर्थशास्त्रेऽप्यस्ति सायङ्गृहपद्धतिः, महाभारते अपि वर्ण्यते। परीक्षित् तथा कृतवान् इत्युक्ते, परीक्षित् राजा। तस्मिन् काले जनानां तादृशः मनोभावः आसीत् यत् यः सायङ्काले वासं प्रार्थयति, वासस्थानं प्रार्थयति, तस्मै स्थानं दीयते। सायङ्काले कश्चन ग्रामः प्राप्यते चेत् तत्रैव कुत्रचित् वासः क्रियते। अग्रे गम्यते चेत् नेक्स्ट् ग्रामः शीघ्रं न लभ्येत। षड्वादनकाले कश्चन ग्रामः प्राप्तः सायङ्काले, तत्रैव वासः। नेक्स्ट् गमनं क्रियते चेत् ग्रामः न लभ्येत, वनमार्गः स्यात्। अथवा रात्रौ 12वादनकाले ग्रामः लभ्येत, दुष्करं प्रयाणं भवति। तदा वासस्थानं दीयते स्म। स्थानं न दास्यामि इति न वदन्ति स्म। परिचयः नास्ति चेदपि स्थानं दीयते स्म। ते स्थानं प्राप्तवन्तः अपि अन्यथा किमपि न कुर्वन्ति, चौर्यम् इत्यादिकं न कुर्वन्ति स्म। इदानीं डेञ्जरस्। अपरिचितस्य यत्किञ्चित् स्थानं दीयते किमपि कुर्यात्। पूर्वकाले तथा नासीत्। तदा कश्चन पथिकः नाम प्रवासी, गन्ता, अध्वगः, प्रवासी कश्चन यात्रिकः, यात्री सायङ्काले किञ्चित् गृहं दृष्ट्वा वासार्थं गतवान्। स्थानं प्रार्थितवान्, कृपया मम स्थानं दीयताम्। तत् गृहस्था काचित् महिला अस्तु इति उक्तवती। इदानीं तथा अङ्गीकारं दत्त्वा अत्र शयनं कुत्र कर्तव्यम् इति निर्दिशति महिला। शयनं कुत्र कुत्र कर्तव्यं, सः अयं श्लोकः।